प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हरतासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् ऋतं वच मे सत्यं वच मे अवत्वं वक्तारामवश्रोतारामवधाताराम् आवानुजानमय सिद्ध्यामपश्चातात् पुरस्तात् पूत्रातादवदक्षिणादात् अवधोधरादात् अवधरादात् शर्वतो मां पाहि पाहि समन्तात् त्वां वाङ्मया चिन्मया त्वं सच्चिदानन्दुदेयसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयो शे सर्वं जगदिदं तत्यो जायते सर्वं जगदिदं तत्यो तिष्ठति सर्वं जगदिदं तैरयमीषति सर्वं जगदिदं तयि प्रत्येति त्वं भूमिरापो नरो निरो नभः त्वं चत्वारि वाग्वदानि त्वं गुणत्रयातीता त्वं देहत्रयातीता त्वं कालत्रयातीता त्वं मूलाधार तृतीयात्मा त्वं योगिनो ध्यान्ति नित्यम्